कालम् कदा चिदम्बरमहानटम् हृदि विचिन्तये त्वामहम् विमृश्य मयि किल्बिषान् अवधुनोत्ययम् नार्हति प्रकाममतिदुष्टधीः मम पदाब्जयोः संसृजम् इति क्षिपसि चेत्प्रभो कमुपयामि भीतस्त्वतः चिदम्बरमहानटम् हृदि विचिन्तये त्वामहम् जनाः कतिकतित्रिगो सकलवेदसारात्मकम् पुरातनजनः कृते सुकृतवंशयैस्त्वाम् किल समर्च्य कृतिनो न किम् दुरितकृत्कथम् त्वामहम् चिदम्बरमहानटम् हृदि विचिन्तये त्वामहम् पतञ्जलितपः फलम् मुनिजनौघजीवातुकम् प्रपन्नजनकल्पकम् विधिहृदब्जसंवासिनम् सुपूजितमहर्निशम् श्रुतिपथैकनिष्ठैर्द्विजैः चिदम्बरमहानटम् हृदि विचिन्तये त्वामकम् डमरुकमृगरोचेष्केशरोचिष्णुपाणिः दरहसितविरजन् मञ्जुळा